हरे भवस्वमां भवोद्भवाय नमः श्रीलक्ष्मीगणाय नमः वयस्नानं समर्पयामि तस्य वाजनः सुरभिरो मुखागरत्रणायोगं सिदाविशदो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलयेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः अधुवादारुदारदेवदुक्षमन्ति सिन्धवः माध्वीर्णसन्दोषधीः मधुनक्तमदोषधि मधुमत्प्रातिपकुम्भजः मधुद्योरस्तुनः नृमामुधाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तत्समभिः क्षेम देवैतं यथायुः तस्य न इन्द्रो भद्रश्रवाः तस्य न पूषा विश्ववेदाः तस्य नस्तारिक्षो रिष्टनेमिः तस्य नो बृहस्पतिर्दधातो ॐ शान्तिः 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 ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव